स्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनीं पद्मालंकृत पाणि पल्लव युगां पद्मासनस्थां श्रियं
वसो न प्रेति गच्छति वसुमानति वसुमान एव भवति इन्द्राय घर्मवदेति घर्मावते एकादशकपालमित्येकादशाकपालम् नरदेवपयते ब्रह्मवर्चसकामयति ब्रह्मवर्चसा महावर्चसमिति ब्रह्मवर्चसं वै घर्मः इन्द्रम् एव घर्मवन्तमिति घर्मावन्तम् स्वेना भागधेयेनेति भागाधेयेनोपेति धावति सा एवास्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसेति ब्रह्मवर्चसे एव भवति इन्द्राय अर्कवदैत्यर्कावते एकादशकपालमित्येकादशाकपालमेवपयते अन्नकाम इत्यन्नकामहार्कः वै देवानाम् इन्द्रौ एवार्कवन्तमित्यर्कान्तौ स्वेन भागधे चेति भागधे धावति सः एवास्मै अन्नम् प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति इन्द्राय घर्मवत इति घर्मावते प्रोडासम् एकादशकपालमित्येकादशाकपालम् नरदेवपयते इन्द्रायावदैति इन्द्रियावदेः इन्द्रायार्कवदैत्यर्कावदे भूतिकामयति भूतिकामहागते इन्द्राय घर्मवदैति घर्मावदे नर्वपदेति शिरः एवास्यते इन्द्राय इन्द्रियावदैति इन्द्रियावदेः आत्मानम् एवास्यतेन करोति यदि इन्द्रायार्कवदैत्यर्कावदेः भूति बोधः एव अन्नाज्जैत्यन्नाज्जे प्रदेते तिष्ठति भवति एव इन्द्राय गुहामुदैत्यगुहामुजे पुरोडासम् एकादशकपालमित्येकादशाकपालो नृतिवपेते यः पाप्मना गृहीतः स्यात् पाप्मा वै अगुहः इन्द्रम् एव गुहामुजमित्यगुहामुजम् स्वेन भागधेयेनेति भागधेयेन वेति धावति सः एव एनम् पाप्मनः इन्द्राय प्रोणादशकपालमित्येकादशाकपालम् नरदेवपेतयम्भीतिप्रवेपैरन्निति प्रावेपैरन् राष्ट्राणि वा अभीति समयोरिति सा योः इन्द्रौ एव वैमृधौ स्वेन भागधेयेनेति भागधेयेनोपेति धावति सः एव अस्मात् मृधाः अपेति हन्ति इन्द्राय रात्रे प्रोणासम् एकादशकपालमित्येकादशाकपालम् नरदेवपेते बद्धः वाः पर्यत्त इति पर्यत्तः वाः इन्द्रौ एव त्रातारम् स्वेन भागधेयेनेति भागधेयेनोपेति धावति सः एव एनमुत्रायते इन्द्रायार्कास्वमेधवदैत्यर्कास्वमेधावदेः प्रोणासम् एकादशकपालमित्येकादशा कपालम् नरदेवपेतेयम् महायज्ञेति महायज्ञः नापनमेदित्युपानमेते वै महायज्ञस्येति महायज्ञस्यान्ते इति तनो इति यदर्कास्वमेधावित्यर्का स्वमेधौ इन्द्रमो एवार्कास्वमेधवन्तमित्यर्कास्वमेधावन्तम् प्रोडासम् एकाद तेन भागधेयेनेति भागधेयेनोपेति धावति सः एव अन्ततः महायज्ञमिति महायज्ञावयति उपेताय महायज्ञ इति महायज्ञः नमति इन्द्राय अन्वज वैत्यनो वृजवे पुरोडासम् एकादशकपालमित्येकादशाकपालो नरदेवपेते ग्रामकाम इति ग्रामकामः इन्द्रम् एवान्वजमित्यनो वृजेन भागधेयेनेति भागधेयेन उपेति धावति तः जातानि सा जातानि एव भवति
करोति गामी एव भवति इन्द्राण्यै चरं निरदेपेते कश्चेदा अदगं श्रेत्य समुद्राय स्यात् इन्द्राणि वै सेनायै देवता इन्द्राणीमेव सेना भागधे जनेति भागधेना उपेति धावति सा एव सेनां समिति सति बल्बजान् अपि समिति न केते गौः यत्राधिष्कर्णे च धिष्कर्णान्यमे हदितिनि अमे हद ददः बल्बजाः उदिते अधिष्कर्णे गवाहमेव येन न्यायमिति आयामभिनीयेत्यभिनीयाः वेदगति इन्द्रायामन्यमत इति मन्यो मतेः मनस्ते पुरोडासमो एकादशकपालमित्येकादशाकपालम् सङ्ग्रामे संयत्तैषां यत्ते इन्द्रियेण वै मन्युना मनसा सङ्ग्राममिति सङ्ग्रामम् इन्द्रौ एव मन्यमन्त्रमिति मन्यो मन्त्रम् मनस्सन्तम् स्वेन भागधेयेनेति भागाधेयेनोपेति धावति सः एव अस्मिन्नेन्द्रियम् मन्यम् मनः दधाति जयति तां सङ्ग्राममिति सङ्ग्रामम् एताम् एव निरतिवपेते हतमदागति हतमनाः स्वयं वापयति स्वयं वापः इव स्यात् एतानि हि वै एतस्मात् अपक्रा क्रान्तानि असायः हतमनः इति हतमनः स्वयं पापैति स्वयं पापः इन्द्रमो एव मन्यमन्तमिति मन्यो मन्तम् मनस्सन्तम् स्वेन भागधेयेनेति भागधेयेनोपेति धावति सः एव अस्मिन्नेन्द्रियम् मन्यम् मनः दधाति न हतमना इति हतमनः स्वयं पापैति स्वयं पापः भवति इन्द्राय दात्रे पुरोडासमो एकादशकपालमित्येकादशाकपालम् निरदेवपेते यः कामये दानकामा इति दानकामाः मे प्रजा इति प्राजाः स्युः इति इन्द्रमो एव दातारम् स्वेन भागधेयेनेति भागधेयेनोपेति धावति सः एव दानकामा इति दानकामाः प्रजा इति प्राजाः करोति दानकामा इति दानकामाः अस्मै इति प्राजाः भवन्ति इन्द्राय प्रदात्र इति प्रदात्रे प्रौढासम् एकादशकपालमित्येकादशकपालम् निरदेवपेते यस्मै प्रथमो इव सत् न प्रदीयेते इति प्रदीयेत इन्द्रमो एव प्रदातारमिति प्रदातारम् सा एव अस्मै प्रेति धावयति इन्द्राय सूत्राम्न इति सूत्राणे एकादशकपालमित्येकादशकपालम् निरदेवपेते अपरुद्ध इत्यपरुद्धः वाहापरुध्यमान इत्यपरुध्यमानः वाह इन्द्रम् एव सूत्रामाणमिति सूत्रामाणम् स्वेन भागधेनेति भागधेन उपेति धावति सा एव येन मन्त्रायते येन परुध्यैत्यन परुध्यः भवति इन्द्रः वै सदङ्गति सादृङ्गदेवताभिः आदिते सा न व्यावृतमिति वै आवृतम् अगच्छते सा प्रजापतिमिति प्रजापतिः उपेति धावति तस्मै एतम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् निरति अवपते तेन एव अस्मिन्नेन्द्रियम् सकरीति याज्ञानुवा वाक्ये इति आज्य अनुवाक्ये अकरोत् वज्रः वै सक्वरी सः येन वज्रः भोज्ये अयन्धा सः अभवत् सः भूतावृति महाधक्षति इति सः प्रजापतिमिति प्रजापतिम् पुनः उपेति अधावत् सः प्रजापतिरिति प्रजापतिः सक्वर्याः अधीति रेवतिः निरति अभिमीता शान्तिः अप्रदाहयेत्यप्रदाहाय यः अलम् श्रियै सन् सदृङ्गति सादृङ्ग समानैः स्यात् तस्मै एकादशकपालमित्येकादशकपालम् निरतिवपेति इन्द्रम् एव स्वेन भागधेयेनेति भागाधेयेनोपेति धावति सः एव अस्मिन्नेन्द्रियम् दधाति रेवति पुराणवाक्येति पुराणवाक्या भवति शान्तिः अप्रदाहयेत् अप्रदाहय सक्वरी याज्ञा वज्रा वै सक्वरी सहायेन वज्रः भूते इन्धे भवति एव
आज्ञा वैष्णवमित्याहाग्रामे सरस्वती आज्य भागे भागः स्यात् भारस्वत्याचरो यदे आज्ञा सर्वाः देवताः विष्णुः यज्ञः देवताभिः च यज्ञेन च अभिधि चरति सरस्वती आज्य भागे चाच भागः भवति वाग् वै सरस्वती वाचायेन अभिधि चरति बारहस्वत्याचरुः भवति ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एवायेन अभिधि चरति प्रतीति वै परस्तात् अभिचरन्तमित्यभिचरन्तम् अभिधि चरति द्वे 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 पूर्णवाक्ये इति पुराण वाक्ये कुर्यात् अदिति प्रयुक्त्या इति प्रायेव यजेताभिचर्यमान इत्यभिचर्यमानः देवताभिः एव देवताः प्रतिचरतीति प्रतिचरति यज्ञेन यज्ञम् वाचा वाचम् ब्रह्मणा ब्रह्मा सह देवताः च एव यज्ञम् च मध्यतः व्यवसर्पतीति अवसर्पति तस्या न कुतः च न वा व्याधैत्युप आव्याधः भवति नायेनभिदरण्यभिदरण्य शृणुते आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालमित्येकादश कपालम् निरदेवपेतयम् यज्ञः अग्निः सर्वाः देवताः विष्णो यज्ञः अग्नेयम् च एव विष्णौ च स्वेन भागधेयेनेति भागधेयेन उपेति धावति द्रौ एवास्मै ये यज्ञम् प्रेति यच्छतः उपेति एनम् यज्ञः नमति आज्ञा वैष्णवमित्याज्ञा वैष्णवम् घृते चरम् निरति वपेति चक्षुष्कामहिर्चक्षुः कामः अग्नेः वै चक्षुषा मनुष्याः वीति पश्यन्ति यज्ञस्य देवाः अग्निम् च एव विष्णौ च स्वेन भागधेयेनेति भागधेयेन वेदि धावति तौ एव अस्मिन् चक्षुः दत्तः चक्षुष्मान् एव भवति धेन्वै वै एतत् रेतः यत् आज्यम् अनडोहः तण्डुलाः मिश्रात् एव अस्मै चक्षुः वेदि जनयति घृते भवति तेजः वै घृतम् तेजः चक्षुः तेजसा एव अस्मै तेजः चक्षुः वेदि रुन्धे इन्द्रियम् वै वीर्यम् रुन्धे भ्रातृव्यः यजमानः अयजमानस्य धरकल्पामित्यधरकल्प प्रतिनिरति भवेत् भ्रातृव्ये यजमानेन अस्य इन्द्रियम् वीर्यम् वृन्दे पुरा वाचा प्रवदितोर्ति प्रावदितो नरदेव यावती एव वाक् आम् अप्रोदितामित्यप्रादिताहम् भ्रातृभ्यश्च वृन्देः तामस्य वाचम् प्रवदन्तीमिति प्रावदन्ति मन्याः वाचः अनुप्रेते वदन्ति ताः इन्द्रियम् वीर्यम् यजमाने दधति आज्ञा वैष्णवमित्याज्ञा वैष्णवम् अष्टाकपालमित्यष्टाकपालौ निरदेव वेदे प्रातः सवनस्येति प्रातः सवनस्य कालकित्या काले सरस्वती आज्य भागे त्याज्य भागः बारहस्पत्याचरुः यत् अष्टाकपाल इत्यष्टाकपालः भवति अष्टाक्षरे अष्टाक्षरः गायत्री गायत्र्यां प्रातः सवनमिति प्रातः सवनम् प्रातः सवनमिति प्रातः एव तेन आप्नोति आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालौ निरदेव वेदे माध्यम् दिनस्य सवनस्य अकाल इत्याकाले सरस्वती आज्य भागे त्याज्य भागः स्यात् भारस्वत्याचरुः यदि एकादशकपाल इत्येकादशकपालः भवति एकादशाक्षरेत्येकादशाक्षरः त्रैष्टवम् माध्यम् दिनम् सवनम् माध्यम् दिनम् एव सवनम् तेन आप्नोति आज्ञा वैष्णवमित्याज्ञा वैष्णवम् द्वादशकपालमिति द्वादशकपालोः तृतीय वेदे तृतीयसवनस्येति तृतीयसवनस्या अकाल इत्याकाले सरस्वती आज्य भागे
ब्रह्मणा ब्रह्म कपालंसी आपनोति सवनाने मैत्रा वरुणमिति मैत्रा वरुणम् एककपालमित्येका कपालो निर्देवभे देवसायी काले याएव असो भ्रातृयस्य वसा अनुबन्धेत्यनुबन्ध्या सोऽति एव एषा एतस्य एककपालमित्येका कपालः भवति नाहि कपालये वसम् अर्हति आप्तम् ऐन्द्रौ एको आदित्यः नाभिति अरोचत तस्मै देवाः प्राहिचित्यै छन्ने तस्मै एतं सोमारौद्रमिति सोमारौद्र ब्रह्मवर्चसामयि ब्रह्मवर्चसा कामः स्यादेतस्मै एतं सोमारौद्रमिति सोमारौद्रं चरं निरतिरभेदे सोमं स एव रुद्रं च स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एवास्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं धत्तः ब्रह्मवर्चसीति ब्रह्मवर्चसि एव भवति
क्वचम् करोति न दुश्चर्मेति दुःचर्मा भवति सोमा रौद्रमिति सोमा रौद्रौ सर्वम् निर्दिवपेति प्रजाकामः सोमः वैरेतो धा इति रेतः धाः अग्निः प्रजानामिति प्राजानाः प्रजनयतेति प्राजनयिता सोमः एव अस्मै रेतः दधाति अग्निः प्रजामिति प्राजाम् रेति जनयति विन्दते प्रजामिति प्राजाम् सोमा रौद्रमिति सोमा रौद्रम् शरम् निरतिवपेते अभिचरण्यभिचरण्ये सौम्यः वै देवतया पुरुषः एषः रुद्रः यत् अग्निः स्वायाः एव देवतायै निष्क्रियेत् निःक्रिया रुद्राय अपीति दधाति ताजग आर्तिर्येति ऋच्छति सोमा रौद्रमिति सोमा रौद्रम् चरम् निरदेवपेति ज्योगामयाभिति ज्योग आमयाभिः वै एतस्य रसः गच्छति अग्नेम् शरीरम् यस्य ज्योग आमयति सोमा देवास्य रसम् निष्क्रीणातीति निःक्रीणाति अग्नेः शरीरम् उतायति इता सुरितिता सुः भव जीवति एव सोमा रुद्रयो सोमा रुद्रयोः वै एतम् ग्रसितम् होतारिति घिजति सः ईश्वरः आर्तिम् आर्तो रीत्या आर्तोः अनड्वान् होत्रा देयः वह्निः वै अनड्वान् वह्निः होता वह्निना एव वह्निम् आत्मानम् स्मरति सोमा रौद्रमिति सोमा रौद्रम् चरम् निरतिवपेते यः कामयेतासे आयतन इत्यायतने भ्रातृव्याम् इति वेदिम् परिगृह्येति परिगृह्या अर्धम् उद्धन्यादित्युत् अन्यात् अर्धम् न अर्धम् परेशः श्रीयात् अर्धम् न अर्धम् युध्मस्य अभ्यादध्यादित्यभिदध्यात् अर्धम् न स्वे एव अस्मै आयतन इत्यायतने भ्रातृव्याम् जनयति ऐन्द्रम् एकादशकपालमित्येकादशकपालम् निरदेवपेते मारुतम् सप्तकपालमिति सप्तकपालम् ग्रामकामगिरि ग्राम कामः इन्द्रम् च एव मरुतः च स्वेन भागधे जेनेति भागधेन उपेति धावति ते एव अस्मै सजातानिति सा जातान् प्रेति गच्छन्ति ग्रामी एव भवति आहवनीय इत्याहवनीये ऐन्द्रम् अधीति श्रेति गारः पत्ये गारः पत्ये मारुतम् पापवस्य सस्येति पापावस्य सस्य विधृत्या इति विधृतिः सप्त सप्तकपालः मारुतः भवति सप्तगणाः इति सप्तगणाः वै मरुतः नस इति गणासः एव अस्मै सुजातानि सा जातान् अवेति रुन्धेः अनोच्यमान इत्यनो उच्यमाने एति सादेति विषमः एव अस्मैः अनुवर्तमानमित्यनो वर्तमानम् करोति एताम् एव निरति उपेतयः कामकेता क्षत्राय च विषे च समदमिति ऐन्द्रस्य अवद्यन्नित्यवाद्यन् रोजाते इन्द्रायान्विति ब्रूहि इति आश्राव्येत्याश्राव्य ब्रूयाते मरुतः यजा इति मारुतस्य अवद्यन्नित्यवाद्यन् ब्रूयाते मरुद्भ्य इति मरुद्भ्यान्विति ब्रूहि इति आश्राव्येत्याश्राव्य ब्रूयाते इन्द्रः यजा इति स्वे एवाजेभ्यः भागदे जगति भाग ये समदमिति समदम् दधाति पितृगुम्हाना इति पितृगुम्हानाः तिष्ठन्ति एताम् एव निर्देवेते यः कामयेदाकल्पेरन् इति यथा देवतमिति कथा देवताम् अवदायेत्यवादाय यथा देवतमिति यथा देवतम् यजेत् भागधेयेनेति भागधेयेन एवायेनाने कथा कथमिति कथा यथम् कल्पयति कल्पन्ते एव ऐन्द्रम् एकादशकपालमित्येकादशाकपालमैश्वदेवमिति वैश्वदेवम् द्वादशकपालमिति द्वादशाकपालम् ग्रामकाम इति ग्रामकामः इन्द्रम् च देव विश्वान् च देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सुजातानिति सा जातान् वेति यच्छन्ति ग्रामी एव भवति ऐन्द्रस्य अवदायेत्यवादाय वैश्वदेवस्येति वैश्वदेवस्य वेति चेत्
अथ इन्द्रश्च उपरिष्टात् इन्द्रियेण एव अस्मै उपगतानिति सा जाता उपाधाय्य पूर्वजमित्युपाधाय्य पूर्वजम् वासः दक्षिणा स जातानामिति स जातानाम् उपहित्याहित्युपाहित्ये पृष्ठये दुग्धे प्रियङ्गवम् चरम् नरदेव वेद मरुद्धैति मरुद्भ्यः ग्रामगाम इति ग्रामगामः पृष्ठये वै पयसः मरुतः जाताः पृष्ठये प्रियङ्गवः मारुताः खलु वै देवतया जाता इति सा जाताः मरुतः एव भागधेयेनेति भागधेयेन उपेति धावति एव अस्मै जातानिति सा जातानि प्रेति गच्छन्ति ग्रामे एव भवति प्रियवती इति प्रियाः राज्यानुवाक्ये इति राज्यानुवाक्ये भवतः प्रियम् एव येन समानानां करोति द्विपदेति द्विपदा पुराणवाक्येति पुराणवाक्या भवति द्विपदगिति द्विपदः एव अवेति रुन्धेः चतुष्पदेति चतुः पदः याच्या चतुष्पद इति चतुः पदः एव पशून अवेति रुन्धेः देवासुरा इति देवासुराः संयत्ताः आसन्ने ते देवाः मिथः विप्रिया इति विप्रियाः आसन्ने ते अन्यः अन्यस्मै ज्येष्ठायाः चतुर्थेति चतुः धावीति अक्रा मन्ने अग्निः वसुभिरिति वसुभिः सोमः रुद्रैः इन्द्रः मरुद्भिरिति मरुद्भिः वरुणः आदित्यैः सह इन्द्रः प्रजापतिभिः प्रजापतिः उपेति अधावतेताम् एतयाः संज्ञान्येति सम् न्यान्याः अयाजयत् अग्नये अट्टाकपालम् निरति अवपते सोमाय रुद्रवदयति रुद्रावदेः चरम् इन्द्राय मरुत्पदे प्रोडासौ एकादशकपालमित्येकादशकपालम् वरुणाय आदित्यवदैत्यादित्यावदेः चरम् ततः वै इन्द्रम् देवाः ज्येष्ठ्याय अभिसमिति अजानतायाः समानैः मिथः विप्र प्रियः स्यादेतम् एतया संज्ञान्येति संज्ञान्याः यादेत अग्नये वसुमदैति वसुमदे पुरोडासौ अट्टाकपालमिच्चट्टाकपालौ निर्देववेत् सोमाय रुद्रवदैति रुद्रावदे चरम् इन्द्राय मरुत्वदे पुरोडासौ एकादशकपालमिच्चैकादशाकपालौ वरुणाय आदित्यवदैत्यादित्यावदे चरम् इन्द्रौ एवायेन भूतम् ज्येष्ठ्याय समानाः अभिसमिति जानतेः वसिष्ठः समानानाहम् भवति हिरण्यगर्भ इति हिरण्यगर्भः आपः हायते प्रजापतये प्रजापतेः सः वेदा पुत्रः मातरम् सः मातरम् सः सोनुः भवते सः भवते पुनर्मघ इति पुनः मघः सः द्याम् और्णोहत् अन्तरिक्षम् सः सुवः सः विश्वा आह भुवः अभवत् सः येति अभवत् उदिति भूत्यम् चित्रम् सः प्रत्यवदति प्रत्नावतेन वेगसा अग्ने जुम्नेन संयते संयराहतन्था भानुना नीति काव्या वेदतः सस्वतः कः हस्तेधानः नर्या पुरुणि अग्निः भुवते रयिपतिरिति रयिपतेः रयीणाम् तत्रा चक्राणः अमृतानि विश्वा हिरण्यवाणि हिरण्यवाणि ओदये सवितारम् उपेति पजेः सह चेत्ता देवता पदम् वामम् अद्य सवितः वामम् ओ स्वाहा दिवे दिवेति दिवे दिवेः वामम् अस्मभ्यमित्यस्माभ्यम् साभिः वामस्याहि श्रयस्य देवा भूरेः अजाधिजा वामभाजगिति वामभाजः पट इत्था पर्वतानाम् खेद्रम् विभर्षि पृथिवी प्रेदीया भूमि प्रवत्पति मह्ना जिनोषि महिनी रमादः स्वाहा विचारिणीति विचारिणी प्रतीति सोभन्ति यक्तोभिरित्यक्तोभि प्रेदीया वाजम् नाहे सन्तम् पेरम् अस्यसि अर्जुनि उदरेण सख्या सजया यः महानारिष्येत् हन्यस्वेति हरि अस्वापीतः अयम्
बाधाते मदम च सुष्मयाम च ब्रह्मा नरः ब्रह्मगतगति ब्रह्मागतः सवर्यनेरकः वायते दुरते सोमदक्षा इति सोमदक्षाः तत्र इति इन्द्रः दधते पृच्छति पृथिवसु तुर्यां मगते हे विष्णोः कृणोमीदते मे जुषद्राजपिविष्टे श्रीविष्टाव्यां वर्धन्तो त्वाहाय इति सुदयः गिरः मे यूयं पाद स्वस्तिभिरिति स्वस्तिभिः सदा नः प्रेति तत् ते अद्य श्रीविष्टेति श्रीविष्टा नाम अर्या सर्वं सामे वयुनानि विद्वाने तं त्वाहाग्नामि तपसं अदवीयानि क्षयन्तम् अस्य रजसः परागे किं यत् ते विष्णो इति परिचक्षमिति परिचक्षम् भोदे प्रेति गते ववक्षे द्विविष्टगति द्विविष्टः अस्ति मा वर्पः अस्मदे अभेति गुहा एतत् यत् अन्यरूप इत्यन्यरूपः समिध इति सम् इदे बहुधा अग्ने दाहादृदेः रजिं वीरवन्तमिति वीरावन्तम् परेण समिति परि ृणुमत इति अग्नेदिनादाः सहस्रिणा दुरः अपेति वृद्धि प्राची इति द्यावा पृथिवी द्यावा पृथिवी ब्रह्मणा सुवाहन शुक्रम् उषसः वीति दिग्युतो अग्निः दाः द्रविणम् वीरपेशा इति वीरपेशाः अग्निर्षयूया सहस्रा शनोति हव्यं यदि ददानाग्नेः धावाणि विभृते दिवि भृताः पुरुत्रेति पुरोत्रा पाणः मध्ये तु भराघतं न तनोः अरेपाः शुचिहिरण्यं ददाते रुक्मः न रोचता सुधा वैदि स्वधावः उभे इति चन्द्रेषु चन्द्रः दर्वीति श्रीनिषे आदने उदो इति नः उदिति भरावायो इति सदा हरिणां युवस्वापोष्याणा वाहते सहस्रिणः रथः येति यातु पाजसा प्रेतिभिः रोचन रोचमानः शोभनः शोभमान कल्याणाः ಸಿಂಗಾರಿಂತ ಮಮ್ಮ
Ha ha ha!
अवपतेत या एवा येषु अमृतम् अदधात् यः मृत्योः
विभीयादेतस्मैताम् प्राजापत्यामिति प्राजापत्यान् कृष्णलामिति सदा कृष्णलाहम् निर्देवपेदे प्रजापतिमिति प्रजापतिभोगेनोपेति धावति सः एव अस्मिन् आयुः दधाति सर्वमहो आयुः येति सदकृष्णलेन सदा कृष्णला भवति सदा युति सदा आयुः पुरुषः सतेन्द्रिय इति सदा इन्द्रियः आयुषि एव इन्द्रिये पूर्णाहुति सर्वमेव सर्वमेवाप्नोति अदोयमेव नाहुति अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्ना विष्णु प्रचोदयात् स्वाहा महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्ना लक्ष्मी प्रचोदयात् स्वाहा Thank you.
गोविंद।